अद्य मे सफलं जन्म चाद्य मे सफलं तपः अद्य मे सफलं ज्ञानं शम्भो त्वत्पाददर्शनात् कृतार्थोऽहं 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 महेश्वर अद्य ते पादपद्मस्य दर्शनात् भक्तवत्सलः शिवः शम्भुः शिवः शम्भुः शिवः शम्भुः शिवः शिवः इति व्याहरतो नित्यं दिनान्यायान्तु यान्तु मे शिवे भक्तिः शिवे भक्तिः शिवे भक्तिर्भवे भवे सदा भूयात् सदा भूयात् सदा भूयात् सुनिश्चला अजन्ममरणं यस्य महादेवान्यदैवतं मा जनिष्यतमद्वंशे जातो वा द्राग्विपद्यताम् जातस्य जायमानस्य गर्भस्थस्यापि देहिनः मा भून्मम कुले जन्म यस्य शम्भुर्न दैवतं वयं धन्या वयं धन्या वयं धन्या जगत्त्रये आदिदेवो महादेवो यदस्मत्कुलदैवतम् हरः शम्भो महादेव विश्वेशामरवल्लभ शिवशङ्कर सर्वात्मन्नीलकण्ठ नमोऽस्तु ते अगस्त्याष्टकमेतत्तु यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इत्यगस्त्याष्टकम्।